ॐ अधात्मानं शिवात्मानं श्रीरुद्धरूपं ध्यायेत् शुद्धस्फटिकसङ्काशं त्रिनेत्रं पञ्चवक्त्रकं गङ्गाधरं दशभुजं सर्वाभरणभूषितं नीलग्रीवं शशाङ्काङ्कन्नागयज्ञोपवीतिनं व्याघ्रचर्मोत्तरीयं च वरेण्यमभयप्रदं कमण्डलवक्षसूत्राणां धारिणं शूलपाणिनं ज्वलन्तं पिङ्गलजटाशिखामुद्योतधारिणं वृषस्कन्धसमारूढम् उमादेहार्दधारिणम् अमृतेनाप्लुतं शान्तं दिव्यभोगसमन्वितं दिग्देवतासमायुक्तं सुरासुरनमस्कृतं नित्यं च शाश्वतं शुद्धं ध्रुवमक्षरमव्ययं सर्वव्यापिनमीशानं रुद्रं वै विश्वरूपिणम् एवं ध्यात्वा द्विजः सम्यक् ततो यजनमारभेत् अधातो रुद्रस्नानार्चनाभिषेकविधिं व्याख्यास्यामः। आदिदेवतीर्थे स्नात्वा उदेत्य शुचिप्रयतो ब्रह्मचारी शुक्लवासा देवाभिमुखस्थित्वा आत्मनि देवता स्थापयेत्। प्रजनने ब्रह्मा तिष्ठतु, पादयोर्विष्णुस्तिष्ठतु, हस्तयोर्हरस्तिष्ठतु, बाह्वोरिन्द्रस्तिष्ठतु, जठरे अग्निस्तिष्ठतु, हृदये शिवस्तिष्ठतु, कण्ठे वसवस्तिष्ठन्तु, वक्त्रे सरस्वती तिष्ठतु, नासिकयोर्वायुस्तिष्ठतु, नयनयोश्चन्द्रादित्यौ तिष्ठेतां, कर्णयोरश्विनौ तिष्ठेतां, ललाटे रुद्रास्तिष्ठन्तु, मूर्ध्न्यादित्यास्तिष्ठन्तु, शिरसि महादेवस्तिष्ठतु, शिखायां वामदेवस्तिष्ठतु, पृष्ठे पिनाकी तिष्ठतु, पुरतः शूली तिष्ठतु, पार्श्वयोः शिवाशङ्करौ तिष्ठेतां, सर्वतो वायुस्तिष्ठतु, ततो भयः सर्वतोऽग्निर्ज्वालामाला परिवृतास्तिष्ठन्तु, सर्वेष्वङ्गेषु सर्वा देवता यथास्थानं तिष्ठन्तु, मां रक्षन्तु यजमानं रक्षन्तु सहकुटुम्बानां रक्षन्तु सर्वान् महाजनान् रक्षन्तु। अग्निर्मे वासिश्रितः वाहृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, वायुर्मे प्राणे स्थितः प्राणो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, सूर्यो मे चक्षुषि स्थितः चक्षुर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, चन्द्रमा मे मनसि स्थितः मनो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, दिशो मे श्रोत्रे स्थिताः श्रोत्रगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, आपो मे रेतसि स्थिताः रेतो हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, पृथिवी मे शरीरे स्थिताः शरीरगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, ओषधिवनस्पतयो मे लोमसुश्रिताः लोमानि हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, इन्द्रो मे बले स्थितः बलगुं हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, पर्जन्यो मे मूर्ध्निस्थितः मूर्धा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, ईशानो मे मन्यौ स्थितः मन्युर्हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, आत्मा आत्मनि स्थितः आत्मा हृदये हृदयं मयि अहममृते अमृतं ब्रह्मणि, पुनर्म आत्मा पुनरायुरागात् पुनः प्राणः पुनराकूतमागात्, वैश्वानरो रश्मिभिर्वावृतानः अन्तस्तिष्ठत्तमृतस्य गोपाः, एवं यदा लिङ्गमङ्गानि सम्रुज्याम् अधैनं गन्धपुष्पाक्षधूपदीपनैवेद्यताम्बूलैरभ्यर्चितदेवमात्मानं च प्रत्याराधयेत्। आराधितो मनुष्यैस्त्वं शुद्धैर्देवासुरादिभिः, आराधया भक्त्या त्वां मां गृहाण महेश्वर, आत्वा वहन्तु हरयः सचेतसश्वेतैरश्वैः सह केतुमद्भिः, वाताजिरैर्बलवद्भिर्मनोजवैराया हि शीघ्रं मम हव्याय शिर्वो,
ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। ईशानमावाहयामि मण्डलान्तर्गतं हिरण्मयं भ्राजमानवपुषं सुशिस्मितं चण्डाधीतिमकण्डविग्रहं चिन्तयेन्मुनिसहस्रसेवितं शङ्करस्य चरिताकृतामृतं चन्द्रशेखरगुणानुकीर्तनं नीलकण्ठ तव पादसेवनं सम्भवन्तु मम जन्म जन्मनि स्वामिन् सर्वजगन्नाथ यावत्पूजावसानकं तावत्तं प्रीतिभावेन लिङ्गेऽस्मिन् सन्निधिं कुरु। ॐ कलशस्य मुखे विष्णुः कण्ठे रुद्रः समाश्रितः मूले तत्तस्थितो ब्रह्मा मध्ये मातृगणा स्मृताः कुक्षौ तु सागरा सर्वे सप्तद्वीपा वसुन्धरा ऋग्वेदोऽयजुर्वेदः सामवेदो ह्यथर्वणः अङ्गैश्च सहिताः सर्वे कलशाम्बुसमाश्रिताः आकलशेषु धावति पवित्रे परिशिच्यते उक्तैर्यज्ञेषु वर्तते। ॐ आपो वा इदगुं सर्वं विश्वाभूतान्यापप्राणापा आपप्पसव आपो नमापो व्रतमापः सम्राडापो विराडापस्वराडापश्चन्दागुष्यापो ज्योतिगुष्यापो यजुगुष्यापः सत्यमापः सर्वा देवता आपो भूर्भुवस्सुवराप। ॐ गंगे च यमुने चैव गोदावरि सरस्वती नर्मदे सिन्धु कावेरी जलेऽस्मिन् सन्निधं कुरु। कावेरी तुङ्गभद्रा च कृष्णवेणी च गौतमी भागीरथीति विख्याताः पञ्चगङ्गा प्रकीर्तिताः। आयान्तु देवपूजार्थं सकलदुरितक्षयकारकाः कलशोदकेन पूजा द्रव्यान् सम्प्रोक्ष्य देवं सम्प्रोक्ष्य आत्मानं च सम्प्रोक्ष्य ॐ त्र्यम्बकै यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योर्मुक्षीयमामृतात्। रत्नसिंहासनं समर्पयामि वागद्धाव्य सम्पृक्तौ वागर्तप्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ वन्दे शम्भुमापतिं सुरगुरुं वन्दे जगत्कारणं वन्दे पन्नगभूषणं मृगधरं वन्दे पशूनां पतिं वन्दे सूर्यशशाङ्कवह्निनयनं वन्दे मुकुन्दप्रियं वन्दे भक्तजनाश्रयं च वरदं वन्दे शिवं शङ्करम्। आवाहितो भव स्थापितो भव सम्मुखो भव सन्निहितो भव सन्निरुद्धो भव अवकुण्ठितो भव प्रसीद प्रसीद। सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः पाद्यं समर्पयामि भवे भवेनाति भवे भवस्व माम् अर्घ्यं समर्पयामि भवोद्भवाय नमः आचमनीयं समर्पयामि वामदेवाय नमः स्नानं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व माम् भवोद्भवाय नमः आपो इष्टामयो भुवस्तानवोर्जे ददातनां महेरनाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वदाम् आपो जनयदाचनः। ॐ हिरण्यशृङ्गं वरुणं प्रपद्येतेऽर्दं मे देहि याचितः यन्मया भुक्तमसाधूनां पापेभ्यश्च प्रतिग्रहः यन्मे मनसा वाचा कर्मणा वदुष्कृतं कृतं तन्न इन्द्रो वरुणो बृहस्पतिः सविता च पुनन्तु पुनः पुनः। नमोऽग्नये सुमते नम इन्द्राय नमो वरुणाय नमो वारुण्यै नमोऽद्भ्यः यदपाङ्क्रूरै यदमेध्यं यदशान्तं तदपगच्छतात् अत्यासनादति पाणाद्यच्च वग्रात् प्रतिग्रहात् तन्नो वरुणो राजा पाणिना आह्यवमर्शतु सोऽहमपापो विरजो निर्मुक्तो मुक्तकिल्बिषः नाकस्य पृष्ठमारुह्य गच्छेद्ब्रह्मसलोकतां यच्चाप्सु वरुणः स पुनात्वगमर्षणः इमं मे गङ्गे यमुने सरस्वतीं सुतिद्यस्तोमगुं सचिता परुष्णियाम् आसिक्निया मरुद्वृदे वितस्तयार्जीकीये शृणुह्यासु सोमयां ऋतं च सत्यं चाभिर्धात्तपसोऽध्यजायतां
ततो रात्रिरजायत ततः समुद्रो अर्णवः समुद्रादर्णवादधि संवत्सरो अजायत अहोरात्राणि विददद्विश्वस्य मिषतो वसीं सूर्या चन्द्रमसौ दाता यदा पूर्वमकल्पयतु दिवं च पृथिवीं चान्तरिक्षमदो शुभः यत्पृथिव्यागुं रजस्वमान्तरिक्षे विरोधसी इमागुस्तदापो वरुणः पुनात्वगमर्षणः पुनन्तु वसवः पुनातु वरुणः पुनात्वगमर्षणः एष भूतस्य मध्ये भुवनस्य गोप्ता एष पुण्यकृतान् लोकानेष मृत्योर्हिरण्मयं द्यावा पृथिव्योर्हिरण्मयगुं सग्गुश्रितगुं शुभः सनस्सुवत्सगुंसि साधीम् आद्रं ज्वलति ज्योतिरहमस्मि ज्योतिर्ज्वलति ब्रह्माहमस्मि योऽहमस्मि ब्रह्माहमस्मि अहमस्मि ब्रह्माहमस्मि अहमेवाहं माञ्जुहोमि स्वाहा अकार्यकार्यवकीर्णिस्तेनो ब्रोणः गुरुतल्पगः वरुणोपामगवर्ष्णस्तस्मात् पापात् प्रमुच्यते रजो भूमिस्त्वमागुं रोदयस्व प्रवदन्ति धीराः आक्रान् समुद्रप्रथमे विधर्मं जनयन् प्रजा भुवनस्य राजा वृषा पवित्रे अधिसाणो अव्ये बृहः सोमो वावृदे सुवाण इन्दुः ॐ हिरण्यवर्णास्य पावकायासु जातः कश्यपो यास्विन्द्रः अग्नीया गर्भन्ददिरे विरूपास्तान आपस्य गुस्योणा भवन्तु यासागुं राजा वरुणो याति मध्ये सत्यानृते अवपश्यन् जनानां मधुश्च्युतस्य सयो या पावकास्तान आपस्य गुस्योणा भवन्तु यासां देवादिविकृण्वन्ति भक्षय्या अन्तरिक्षे बहुधा भवन्ति याः पृथिवीं पयसोन्दन्ति शुक्रास्तान आपस्य गुस्योणा भवन्तु शिवे नमा चक्षुषा पश्यतापस्य वया तनुवोपस्पृजतत्वचं मे सर्वागुम् अग्निगुं रप्सुसदोहुवे वो मयि वच्चो बलमोजो निदत्ता ॐ आपो इष्टामयो भुवस्तानवूर्जे दधातनां महेरनाय चक्षसे यो वस्यवतमो रसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वदाम् आपो जनयदाचनः आप्यायस्व समेतु ते विश्वतः सोमवृष्णियं भवावाजस्य संगते सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्व मां भवोद्भवाय नमः आप्यायस्वमधिन्तम सोम विश्वाभिरूतिभिः भवानः सप्रदस्तमः सन्तेपयोगुंसि समुयन्तु वाजाः संवृष्णियान्यभिमातिशाहः आप्यायमानो अमृताय सोमदिविस्रवागुस्युत्तमानि दिश्वा दधिक्रावुन्नो अकारसञ्जिष्णोरस्वस्य वाजिनः सुरभिनो मुखाक्रत्रण आयोगुं शितारिषतु वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलप्रमदनाय नमः सर्वभूतदमनाय नमो मनोन्मनाय नमः शुक्रमसि ज्योतिरसि तेजोसि देवो वत्सवितोत्पुनात्वच्चिद्रेण पवित्रेण वसो सूर्यस्य रश्मिभिः घृतं हिमक्षिरे घृतमस्य योनिर्घृते श्रितो घृतमस्य धामाम् अनुस्वदमावहमादयस्व स्वाहा कृतं वृषभक्षि हव्यम् अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः दिवि श्रयस्वान्तरिक्षे यतस्व पृथिव्या सम्भव ब्रह्मवर्चसमसि ब्रह्मवर्चसा यत्वा मधुवातारुतायते मधुक्षरन्ति सिन्धवः माध्वीर्णः सन्त्वोषधीः मधुनक्तमुतो शशि मधुमत्पार्थिवगुं रजः मधुध्यौरस्तु नः पिता मधुमानो वनस्पतिर्मधुमागुम् अस्तु सूर्यः माध्वीर्गावो भवन्तु नः यन्मधुनो मदव्यं परमन्नाद्यं वीर्यं तेनाहं मधुनो मदव्येन परमेणान्नाद्येन वीर्येण परमोऽन्नाधो मदव्योसानीं
तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् स्वाधुपवस्व दिव्याय जन्मने स्वादुरिन्द्राय सुहवीतु नाम्ने स्वादुर्मित्राय वरुणाय वायवे बृहस्पतये मधुमागुम् अदाभ्यः ताः शर्करा अभवन्तः शर्करा नागुं शर्करत्वं वज्रो वै शर्कराः पशुरग्निर्यच्चक्कराभिरग्निं परिमिनोति वज्रेणैवास्मै पशून् परिगृह्णाति तस्माद्वज्रेण पशवः परिगृहीतास्तस्मास्तेयानस्तेयसो नोपहरते त्रिसप्ताभिः पशुकामस्य परुमिणियातु तानस्य वा शर्कराः सन्तु सर्वाः अग्नेरेतश्चन्द्रगुं हिरण्यम् अद्भ्यः सम्भूतममृतं प्रजासु तस्संवरन्नुत्तरतो निधाय अतिप्रयच्चन्दुरित्यन्तरेयम् ॐ ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो याः परिनीर्या अपला अपुष्पायाश्च पुष्पिणीः बृहस्पतिप्रसूतास्तानो मुञ्चन्त्वगुम् असः गन्धद्वारान्तुरादर्शा नित्यपुष्टाङ्करीषिणीं ईश्वरीगुं सर्वभूतानां तामियोपह्वये श्रियम् योपां पुष्पं वेदां पुष्पवान् प्रजावान् पशुमान् भवति चन्द्रमा वा अपां पुष्पं पुष्पवान् प्रजावान् पशुमान् भवति आयने ते परायणे दूर्वारोहन्तु पुष्पिणीः रथाश्च पुण्डरीकानि समुद्रस्य गृहा इमे तस्सु वर्णगुं हिरण्यमभवतु तस्सु वर्णस्य हिरण्यस्य जन्म एवगुं हिरण्यस्य एवगुं सुवर्णस्य हिरण्यस्य जन्म वेदां सुवर्ण आत्मना भवति मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रियामानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान् मानो रुद्रभावितो वधीर्हविष्मन्तो नमसा विधेमते काण्डात् काण्डात् प्ररोहन्ति परुषः परुषः परीं ये वानो दूर्वे प्रतनुसहस्रेण शतेन च त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृतात् स्वाध्वीं त्वा स्वाधुनां तीव्रां तीव्रेणाम् अमृताममृतेन मधुमतीं मधुमताम् ॐ सहि रत्नानि दाशुषे सुवाति सविता भगः तं वागं चित्रमीमहे सद्यो जातं प्रबध्यामि सद्यो जाताय वै नमो नमः भवे भवेनातिभवे भवस्व मां भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः कलविकिरणाय नमो बलविकिरणाय नमो भलाय नमो बलप्रमथनाय नमः सर्वभूतधमनाय नमो मनोन्मनाय नमः अघोरेभ्योदघोरेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात् ईशानः सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो अतिथिर्देवा गन्धर्वा मनुष्या पितरोऽसुरास्तेषागुं सर्वभूतानां माता मेदिनी महती महीं सावित्री गायत्री जगद्गुर्वी पृथ्वी बहुला विश्वा भूता कथमाकाया सा सत्येति वृतेति वसिष्ठः आपो इष्टामयो भुवस्तानवूर्जे ददातनां महेरनाय चक्षसे यो वस्यवतमोरसस्तस्य भाजयते हनः उशतीरिव मातरः तस्मा अरङ्गमामवो यस्य क्षयाय जिन्वताम् आपो जनयदाचनः ॐ अस्य श्रीरुद्राध्याय प्रश्नमहामन्त्रस्य अघोरऋषिः अनुष्ठुप् संकर्षणमूर्त्यस्वरूपो योऽसावादित्यः परमपुरुषस्य रुद्रो देवता नमः शिवायेति बीजं शिवतरायेति शक्तिः महादेवायेति कीलकं श्रीसाम्ब सदा शिवप्रसादसिद्ध्यद्दे अभिषेके विनियोगः
ఓం నమః శంభవే చ అగ్నిహోత్రాత్మనే అంగుష్ఠాభ్యా నమః మయోభవే చ దర్శపూర్ణమాసాత్మనే తజ్జనేభ్యా నమః నమః శంకరాయ చ చాతుర్మాస్యాత్మనే మధ్యమాభ్యా నమః మయస్కరాయ చ నిరుఢపస్బంధాత్మనే అనామికాభ్యా నమః నమః శివాయ చ జ్యోతిష్ఠోమాత్మనే కనిష్ఠికాభ్యా నమః శివతరాయ చ సర్వకృత్వాత్మనే కరతలకరపృష్ఠాభ్యా నమః నమః శంభవే చ అగ్నిహోత్రాత్మనే హృదయాయ నమః మయోభవే చ దర్శపూర్ణమాసాత్మనే శిరసే స్వాహా నమః శంకరాయ చ చాతుర్మాస్యాత్మనే శిఖాయై వషటు మయస్కరాయ చ నిరూఢపస్బంధాత్మనే కవచాయహం నమః శివాయ చ జ్యోతిష్ఠోమాత్మనే నేత్రత్రయాయ వౌషటు శివతరాయ చ సర్వకృత్వాత్మనే అస్త్రాయ పటు ఓం భూర్భువస్సువరోమితి దిగ్బంధః ఆపాతాళనభస్థలాంతభువన బ్రహ్మాండమావిస్ఫురతు జ్యోతిస్ఫాటికలింగమౌలివిలసత్పూర్ణేందువాంతావృతైః అస్తోకాప్లుతలోకమీశమనిశన్ రుద్రానువాకాంజపన్ ధ్యాయే దీప్ససిద్ధయే ధ్రుపదం విప్రోభిషించేచ్చివం బ్రహ్మాండవ్యాప్తదేహా భసిత మృషా భాసమానా భుజంగైః కంఠే కాళాకబద్ధా కలితశిఖలాశ్చండకోదండహస్తాః త్రక్షా రుద్రాక్షమాలా సలిత ఉపసా శాంభవా మూర్తిభేదాః రుద్రా శ్రీరుద్రసూక్త ప్రకటతి భువాన ప్రయచ్చంతు సౌఖ్యం శుద్ధస్ఫటిక సంకాశం శుద్ధ విద్యా ప్రదాయకం శుద్ధం పూర్ణం చిదానందం సదా చిమహం భజే. ఓం గణానాం త్వా గణపతిగుం హవామహే కవిం కవీనాముపమశ్రవస్తమం జ్యేష్ఠరాజం బ్రహ్మణాం బ్రహ్మణస్పద ఆనశృణ్వన్నోతిభిः సీదసాదనం. ఓం శ్రీమహాగణాధిపతయే నమః. చంచ మే మయశ్చ మే ప్రియంచ మే కామశ్చ మే సౌమనసశ్చ మే భద్రంచ మే శ్రేయశ్చ మే వస్యశ్చ మే యశశ్చ మే భగశ్చ మే ద్రవిణం చ మే యంతా చ మే ధత్తా చ మే క్షేమశ్చ మే ధృతిశ్చ మే విశ్వంచ మే మహశ్చ మే సంవిచ్చ మే జ్ఞాతంచ మే సోశ్చ మే ప్రసోశ్చ మే శీరంచ మే లయశ్చ మృతంచ మే మృతంచ మే యక్ష్మంచ మే నామయశ్చ మే జీవాతుశ్చ మే దీర్ఘాయుత్వంచ మే నమిత్తంచ మే భయం చ మే సుగం చ మే శయనం చ మే శూషా చ మే సుదినం చ మే. ఓం శాంతి శాంతి శాంతి.